नमस्ते शिवे शर्मदे सर्वशक्ते उमे सर्वविद्यास्वरूपे विरक्ते नमः स्वस्य भक्तेषु कारुण्ययुक्ते नमस्ते शुद्ध शुद्धबुद्धे नमः शङ्करज्ञानदात्री विधात्री नमः कालरात्रि नमस्ते सवित्री समस्तप्रपञ्चादिसंहारकर्त्री नमस्ते विजेत्री हिमाद्रीशपुत्री नमो वैखरीरूपनादात्मिकायै नमो मध्यमारूपयोगात्मिकायै नमस्ते स्तु पश्यन्तिरूपात्मिकायै नमस्ते पराख्यायै मूकाम्बिकायै नमस्ते वशिन्यै नमः कुण्डलिन्यै नमः हंसयुक्तात्मिकायै जनन्यै अविद्यान्धकारापहायै धरण्यै नमस्तेऽम्बिकायै नमो शम्भुपत्न्यै नमो वैन्दवस्तानवासे सुहासे सहस्रार सहस्रारपद्मे सदा श्रीविलासे सुसौपर्णिकातीरवासे प्रकाशे